असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि समुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तुहिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी। त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितम्। समृद्ध्या यत्तासां बहिरपि स मुक्तामणिधरः।